मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरीशं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरीशं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणा भवेत्। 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 अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीसमक्षान्तारं वन्दे लङ्काभयङ्करम्। अञ्जनीनन्दनं वीरं जानकीशोकनाशनं
कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षातारं वन्दे लङ्काभयङ्करम् वन्दे लङ्काभयङ्करं वन्दे लङ्काभयङ्करं वन्दे लङ्काभयङ्करं वन्दे लङ्काभयङ्करं वन्दे लङ्काभयङ्करं लङ्काभयङ्करं लङ्काभयङ्करम्